पथ पल्लभ्यते नान्नोन्मचादि संप्रतिष्ठा अश्वत्थमेनं सुविरूढमूलं शस्त्रेण गूढेन चित्वा हपातं परिमर्दितव्यं जस्मिन् गतानिबन्धिर्भिः त्वमेव चाद्यं पुरुषं प्रपदे जाता पपुत्री पशुता पुराण निर्माणमोहादितसङ्गदोषा आधारमतैर्य विनिवृतवामा द्वन्द्वे विमुक्ता सुखदुःखङ्गी रक्षन्त्यमूढा पदमव्ययात् न तपसायात् सृजा न संसात् न प्लावकः जगत्त्वनिवर्तते उत्तमम् ममेवांश जीवलोके जीव भूता सनातन मनसष्ट निन्द्रियाणि प्रसंस्थानि कष्टानि पछापुत्रक्रमतिसुरः गृहीतनानि वायुबन्धानि वायोषात् सत्रं च क्षुपासनं च रसनं प्राणिमेव च आदिष्टाय मनसाय विषयानुसेवते उत्क्रामान्तस्थितं व्यापि भोजनं भगवानित्यं विमूढाः तु पश्यन्ति ज्ञानचक्षुषा पश्चाज्ञानमवस्थितं जतन्ते प्रकृतमान्यं नैनं पश्यन्त चेतसा यदादित्यगतं तेजो जगद्भासयतेऽखिलं यचन्द्रमसि जाग्यो ततो विद्मामकम् गामानि सचभूतानि धारणाय पञ्चमोजसा पुष्पामि युधसि सर्वा समभूत्या रसात्मनः अहं वैश्वानरो भूत्वा प्राणिदेहमाश्रितः प्राणापानसमायुक्तः पच्यमानः चतुर्विधम् सर्वस्य चाहं हृदि निविष्टः माता स्मृतिज्ञानमोहन च वैदेशशैवैरहमेव वेद्या वेदान्तकृतव्यपीतिवा द्रवीमौ पुरुषौ लोके खेरश्चाक्षर एव च खेराः सर्वाणि भूतानि कुटश्च खेरौ उच्यते उत्तमं